अस्माकं सनातन वैदिक परंपरायां पर्वणां माहात्म्यं सर्वोपरि जेगीयते। यथा संवत्सरान्तर्गतेषु यानि पर्वाणि जायन्ते तानि सांवत्सरिकाणि पदेन व्यवह्रियन्ते। केचित्तु अवसरप्राप्तानि भवन्ति। एवमेव संप्रदायविशेषानुयायिनां पर्वाणि संप्रदायविशेषम् आमनन्ति विद्वांसः। अनेन प्रकारेण वैविध्येऽप्यस्माकं देशे पर्वणां पङ्क्तिषु महाकुम्भपर्वस्य मानं न केवलं भारतवासिनो जनाः प्रत्युत निखिलेऽपि भूमण्डले यावन्तो हैन्दवो जनाः निवसन्ति तानि सर्वाणि सम्भूय अस्मिन् महाकुम्भे प्रयागनगरे आगत्य गंगा यमुनान्तर्गता सरस्वती संगमे स्नानं विधाय आत्मानं कृतकृत्याः भवन्ति। इदं पर्व अखण्ड भूमण्डलाखण्डबोधकम् इत्यपि वक्तुं शक्यते। कुम्भ शब्दोऽपि देवासुराणाम् अमृतकलशप्राप्तये सम्भृतं संग्रामं द्योतयति। नूनं वयं भारतीयाः धन्याः, यतोऽप्यत्र धन्याः महाकुम्भसदृश निखिल भुवन पावनी उभयत्र सिद्धिप्रदात्री प्रकृतेः अर्चनं विधात्री सर्वसमभाव भावयन्ति विश्वबन्धुत्व भाव प्रकटयन्ति सनातन संस्कृतिः। विश्वपटले का परा संस्कृतिः यस्यां भिन्न भिन्न प्रान्तीयानां विविध वेशभाषाभूषितानां मानवानाम् एकत्र एतादृशः समवायः समायाति। मन्येऽहं नैतादृशी काचिदन्या संस्कृतिः। अस्मिन् प्रसंगे महाकुम्भपर्वणः कालः 12 पूर्णकुम्भस्य पश्चात् आयातः तीर्थराजे प्रयागे। इदानीं समये सूर्यचन्द्र बृहस्पतीनां विलक्षण संयोगो जातः। अस्मिन् पुण्यावसरे भानुमकर राशौ देवगुरुश्च वृषराशिस्थो भवति। 12 वर्षानन्तरम् एव अयं कालः प्रभवति। स्कन्दपुराणे प्रोक्तमपि माघे वृषगते जीवे मकरे चन्द्रभास्करौ अमायाञ्च तदा योगः कुम्भाख्यस्तीर्थनायके। अस्माकं महान् संस्कृतेः परिचायकाः वेदपुराण शास्त्रादयो ग्रन्थाः वर्तन्ते। तेषु ग्रन्थेषु प्रयागस्य च अतिविशेषं माहात्म्यं समुपवर्णितम्। अत्र संगमस्थले स्नानमात्रेण मनुष्यस्य सर्वाणि किल्बिषानि मुच्यन्ते। एवं शुद्ध मनसा स्मरणेन सर्वकामानि अपि सिद्ध्यन्ति। माहात्म्यमिदं केवलं तीर्थराज प्रयागस्यैवास्ति, नान्यस्य कस्यचन। प्रयागे सम्प्राप्य जनैः यथाशक्ति दानमपि कर्तव्यम्। तत्र दानं प्रकर्तव्यं यथा विभव संभवम्। तेन तीर्थफलं चैव वर्धते नात्र संशयः। न केवलं दानात् मरणात् अप्यत्र मानवः रुद्रलोकं प्राप्नोति। वटमूलं समासाद्य यस्तु प्राणान् विमुञ्चति सर्वलोकान् अतिक्रम्य रुद्रलोकं स गच्छति। अन्यच्च या गतिः योगयुक्तस्य सत्यस्थस्य च मनीषिणः सा गतिः त्यजतः प्राणान् गंगा यमुना संगमे। प्रयागराजोऽयम् इतरतीर्थेभ्यः फलवैशिष्ट्यात् तीर्थराज नाम्ना प्रसिद्धः। वैशिष्ट्यम् अस्य प्रतिपादयता महर्षिणा प्रोक्तम्। यथा सर्वेषु भूतेषु ब्रह्म सर्वत्र पूज्यते, ब्राह्मणे चाति यत्किंचित् तद्ब्राह्म इति प्रोच्यते। एवं सर्वेषु भूतेषु ब्रह्म सर्वत्र पूज्यते, तथा सर्वेषु लोकेषु प्रयागं पूजयेत् बुधः। तीर्थराजम् अनुप्राप्य न चान्यत् किंचिदर्हति। को हि देवत्वमासाद्य मनुष्यत्वं चिकीर्षति। माहेश्वरो वटो भूत। प्रयागे तीर्थराजेऽस्मिन् सर्वाणि तीर्थानि सदैव निवसन्ति। 10 तीर्थसहस्राणि 3 कोट्यस्तथा पराः प्रयागे संस्थिता नित्यम् एवमाहुर्मनीषिणः। अत्र कल्पवासस्यापि विशिष्टं माहात्म्यम् अस्ति। ब्रह्मचारी वसेन्मासं पितॄन् देवांश्च तर्पयेत्, ईप्सितान् लभते कामान् यत्र यत्राभिजायते। अत्र असंप्राप्तानां मनुष्याणां का गतिः भवति
तदपि उक्तम् न ते जीवन्ति लोकेऽस्मिंस्तत्र तत्र युधिष्ठिर ये प्रयागं न सम्प्राप्तास्त्रिषु लोकेषु वञ्चिताः। तीर्थपर्वणोः अपि इतरेतर सम्बन्धः उभाउभयोः महिमानं प्रकाशयतः उक्तं ग्रहणे काशी मकरे प्रयागः इति विख्यातमेव। सितासिते सरिते यत्र संगते तथा तत्राप्लुतास्ते दिवमुत्पतन्ति इति श्रुतिः इति तीर्थनायकस्य सनातनस्वरूपं बोधयति। एवमेव श्रीमद्भागवतेऽपि स्मर्यते तीर्थस्वरूपाः भगवद्विभूतयः चरणसञ्चरणैः स्थानानि पुनानाः तीर्थं प्रादुर्भावयन्ति। अग्निपुराणे उक्तम् 10 तीर्थसहस्राणि 60 कोटिस्तथा पराः तेषां सान्निध्यमत्रैव प्रयागं परमं ततः। स्कन्दपुराणे प्रयागशब्दस्य व्युत्पत्तिः प्रकृष्टः सर्वयागेभ्यः प्रयागमिति गीयते। दृष्ट्या सर्वयागेभ्यः प्रयागमिति गीयते। प्रयागमिति तन्नाम कृतं हरिहरादिभिः। प्रयागक्षेत्रे सर्वे माधवप्रभृतयो देवाः समाविष्टाः भवन्ति। प्रयागे बहूनि दर्शनीयानि स्थलानि वर्तन्ते। तत्रापि विशेषेण त्रिवेणी माधवं सोमं भारद्वाजं च वासुकिं वन्दे अक्षयवटं शेषं प्रयागं तीर्थनायके। श्लोकोऽयं परम्परागतप्रसिद्धः। माहेश्वरो वटो भूत्वा तिष्ठते परमेश्वर ततो देवाः सगन्धर्वाः सिद्धाश्च परमर्षयः रक्षन्ति मण्डलं नित्यं पापकर्म निवारणात्। मत्स्यपुराणे सुस्पष्टमिदं प्रतिपादितम्। प्रयाग समीपवर्तीनि तीर्थेषु दुर्वासाश्रमः, ऐन्द्रीदेवी, लाक्षागृहं, सीतामढ़ी, इमिलियन देवी, ऋषियन, राजापुरम, श्रृंगवेरपुरम, कड़ा नामानि स्थानानि दर्शनीयानि सन्ति। अत्रैव प्रयागनगरं जैनतीर्थस्थानानि अपि वर्तन्ते। अक्षयवट नामो स्थावरो महादेव विग्रहाः जैनैरपि पूज्यन्ते। वैशिष्ट्यमत्र स्थावरो महादेव विग्रहः वृक्षस्य छायातटे ऋषभदेवः तपश्चचार। सुविदितम् एवेदं यत् प्रत्यब्दं मकरसंक्रांति समये भारतवर्षस्य संत महात्मानः सद्गृहस्थाश्च कल्पवासं मासपर्यन्तं संगमतटे एव निवसन्तः स्नान दान व्रत कथा श्रवणादिभिः आत्मानं धन्यं मन्यन्ते। तदुक्तं रवेर्मकर संक्रान्तौ प्रयागे स्नानदानयोः फलमानं न शक्नोति कर्तुं ब्रह्मापि तत्त्वतः। श्रुतिस्मृतिपुराणेषु रामायण महाभारते च ऋषिभिः बहुधा संगम वर्णनं वर्णितम्, परन्तु तत्सर्वम् आर्षमेव। यद्यपि महाभारतादौ कुम्भपर्वस्यापि वर्णनं प्राचुर्येण, तथापि सम्राट् विक्रमादित्यस्य नवरत्नेष्वन्यतमः महाकवि कालिदासस्य प्रयागवर्णनं तथा संगमस्थल नदीनां परस्परसमागमवर्णनं सर्वातिशायीति धिया मया सहृदयप्रमोदाय स्वगिरा प्रस्तूयते। लङ्काविजयानन्तरं पुष्पकारूढस्य ससीतः श्रीरामः अक्षयवटं दर्शनानन्तरं गंगा यमुना सरस्वतीनां वर्णनं करोति। सीतां प्रबोधयन् श्रीरामः कथयति यत् गंगा यमुना तरंगैः भिन्नप्रवाहाः अतीव शालते। क्वचित् प्रभालेपिभिः इन्द्रनीलैः लसिता मुक्तामयी यष्टिरिव, अन्यत्र कमलैः उत्खचितानुसरा श्वेतपङ्कजानां माला इव, क्वचित् कादम्बसंसर्गवती
प्रियमानसानाम् आकाशचारिणां पक्षीणां पंक्तिरिव। कालागुरुवत् चन्दनकल्पिता भुवः भक्तिरिव। क्वचित् छायाविलीनैः तमोभिः कर्पूरीकृता चान्द्रमसी प्रभा इव। अन्यत्र छिद्रेषु परिलक्षितप्रकाशा शरदभ्रलेखेव शुभ्रा। क्वचित् कृष्णसर्पालङ्कृता महादेवयष्टिरिव। एवं यमुनातरङ्गैः भिन्नप्रवाहा गङ्गा शोभते। सीते पश्य पश्य गङ्गायमुनयोः सङ्गमवर्णनम्। क्वचित् प्रवाहा लेपिभिः, क्वचित् खगानां प्रियमानसानां, क्वचित् प्रभाचान्द्रमसि तमोभिः, क्वचिच्च कृष्णो रगभूषणेव इत्यादि बहुभिः सन्दर्भैः प्रयागे गङ्गायमुनयोः सङ्गमवर्णनं वर्णितम्। श्री रामचन्द्रमुखात् गङ्गायमुनयोः सङ्गमस्नानमाहात्म्यं कालिदासः अनुवदति। समुद्रपत्न्योर्जलसन्निपाते पूतात्मनामत्र किलाभिषेकात् तत्त्वावबोधेन विनापि भूयस्तदुत्यजां नास्ति शरीरबन्धः। अत्र यद्यपि उपनिषत्सु ज्ञानमन्तरा न मोक्ष इति श्रूयते, तथापि गङ्गायमुनयोः सङ्गमे स्नानात् तत्त्वावबोधेन विनापि अत्र मरणानन्तरं पुनः शरीरबन्धो न भवति। एवं अपौरुषेयात् मन्त्रब्राह्मणात्मकत्वात् वेदात् आरभ्य कालिदासादि महाकवीनां काव्यकलासु वराहमिहिरादि ज्योतिषाचार्येषु ज्योतिषदृष्ट्या 12 वर्षानन्तरं हरिद्वार नासिक उज्जयिनी कुम्भपर्वाणि अतीत्य 44 वर्षानन्तरं पुनः तीर्थनायके प्रयागे यदा कुम्भस्य योगो भविष्यति तदा अस्मदुत्तराधिकारिणः सर्वे प्राणिनः सर्वप्राणिसमभाव भावनया विश्वकल्याणकामनया च श्री परमेश्वर प्रीत्यर्थं संकल्पपूर्वकं गङ्गायमुनयोः सङ्गमे स्नान दान देवर्षि पितृतर्पणैः अभ्युदयात्मिकं निःश्रेयसात्मकं च जीवनं यापयित्वा मोक्षगामिनो भविष्यन्ति। महाकुंभ प्रसंगे बहूनि वर्णनानि सन्ति, परन्तु विस्तारभयात् अत्रैव विरम्यते।